हरि ओं लक्ष्मीनाथसमारम्भं नाथयामनमध्यमम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्परं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् श्रीमन्वेङ्कटनाथार्य कवितार्केसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि श्रीमद्वेङ्कटनाथार्य कवितार्केसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि ईशानं जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तक्षान्तिसंवर्धिनीं पद्मालां तपाणिपल्लवैवां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरं मानवातीतप्रथितविभवां मङ्गलं मङ्गलानां मोक्षपीठं मधुविजयेन भूषयन्तं स्वकान्त्या प्रत्यक्षानुस्रवि विकमहिमप्रार्थनीनां प्रजानां श्रेयो मोत्यं श्रियमशरण्यस्वां शरण्यां प्रपद्ये आविर्भावकलसरजदावध्वरे वापि यस्याः स्थानं यस्याः ससजवनं विष्णुवक्षस्थलं वा भूमा यस्याः भुवनमखिलदेवी दिव्यं परं वास्तोक्तप्रज्ञै नवधिगुणस्थूयसे सा कथं त्वं स्वतवस्यं दिशति भवति देहिभिः स्पूयमानाः तमेव मत्वा वनितरगता स्तोतमासंसयमानः सिद्धारम्भसकलभुवनश्लाघनीयो भवेयं शिवापेक्षसवचरणयोगश्रेयसे कस्य न स्यात् यस्यां कलाद्भवति कल्पाद्भवति कमले यत्र देहिन्यमीषां जन्मस्थेम प्रलयरचनाजङ्गमानां तत्कल्याणं किमपि यामनामेकलक्ष्यं समाधो पूर्णतेजः स्फुरति भवति पादालक्षारसाङ्कं निष्प्रच्युकप्रणयघटितं देवीं निध्यानपायं विष्णुस्तं चेतस्नवधिगुणं द्वन्द्वमान्योन्यलक्ष्यं शेषचित्तं विमलमनसं मौर्यश्रुतीनां सम्पद्यन्ते विहरणविधौ यस्य शय्या विशेषाः उद्देशस्थं जनने भजतोर्गितोपातिबन्धं प्रत्युगोपे अवयोरेकशेषत्वयोगात् पद्मे प्रत्युस्तवश्च निगमैर्नित्य मनिष्यमानो नावस्येदं भजति महिमानान्तरयन्मानसं नः पश्यन्ति सुश्रुतितपरितस्फुरवृन्देन सार्धं मज्जे कृत्य त्रिगुणफलकं निर्मतस्थानभेदं विश्वाधीशप्रणयिनी सदा भ्रमज्योतवृत्तौ ब्रह्मे साध्य ददते योरक्षरसारप्रचारम् अस्य सेनात्वमसि जगत्संश्रयन्ति मुकुन्दं लक्ष्मीः पद्माजलतनया विष्णुपत्नी इन्दिरेति यन्नामानि श्रुतिपरिवन्यानि नावर्तयन्तो न आवर्तन्ते धुरितपवनप्रेरिते जन्मचक्रेः तमेवाहु कतिचिदिपरे तत्प्रियं लोकनाथं किं तैरन्तः कलिमिनैः किञ्चोऽधुत्यूयमग्नैः वत्सम्प्रीत्य विहरति अरोसमुखीनां श्रुतीनां भावारूढौ भगवते अर्युनिभां दैवतीं दम्पतीरहम् आपन्नातिप्रशमनविदो बद्धदीक्षस्य विष्णोराचुक्यस्त्वां प्रेयसचरमकै मयि कुमुतोऽप्यतोपपन्नां प्रादुर्भावैरपि समतनः प्राद्वमन्नीयसे त्वं दोरितो क्षिप्तरैरिव क्षेप्तैरिव मधुरता शुद्धरासे स्तरङ्गैः
दत्ते स्वं अरिमलकते तावकी मूर्तिराज्याः शृङ्गस्तनभरतनाथप्ता न धावा यस्यां गच्छन्तु दयविलयैर्नित्यमानसिन्धा विस्सावि गोल्लसितलहरी भ्रमव्यक्तीयसेः असंसारं विततमखिलं वाग्मयं यद्विभूतिर्यभ्रो भङ्गात् कुसुमधनुसः किङ्करो मेरुधन्वा यस्यां नित्यं नयनशतकैरेकलक्षो महेन्द्र पद्मेतासं परिणतिर्लसो भावलेशैस्वदीयैः अग्रे भर्तु सरस्वजमये भद्रपीठे निषण्णाम्भुरासे लधिगतसुधा संभवाद्भुतित्वां त्वां पुष्पापारस्थगितभुवनैः पुष्कलावर्तकार्यैः क्लप्तारम्भा कनककलशैरभ्यसञ्च इन्द्रजेन्द्राः आलोक्य तव अमृत सहजे विष्णुवक्षस्थलस्तां शापाक्रान्तशरणं मुखमन्यवरोधाश्रुयेन्द्राः लब्धा भूयस्त्रिभुवनमिदं लक्ष्यं तत्कटाक्षैः सर्वाकारस्थिरसमुदयं सम्पद्यन्तं निर्वसन्ति आत्रत्राणव्रतिरमृतासारनीलाम्बुवाहै नामुषसि मिषतामन्तरङ्गैरपाङ्गैः यस्यां दिश विहरते देवी दृष्टिस्त्वदीया तस्यामहमहमिकां तन्मते सम्बोधकाः योगारम्भवति मनसो यस्मै जैकान्तयुक्तं धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां तेषां भूमधने प्रतिगृहाधम्ब राधामुदेर्वराधानित्यं निर्यां चाधिकमधिकं वाञ्छितानं वसूनां श्रेयस्कामकमलनिलये चित्राम्नाय वाचं चूडापीडं तव सदयगं चेतसा धारयन्तः छत्रछाया सुभगशिरसश्यामलस्मे स्फेशपास्वाः श्लाघशब्दश्रवणमुदितः स्वदृणे स्वञ्चरन्ति भूरिकर्तुं कुशलमकलं जेतुम् अधा नरातिं धूरीकर्तुं धूरितुमाध्यामविद्याम् अम्बसम्भावितगजनग्रामसीमन्तरेक मालम्ने विलमनसो विष्णुकान्ते दयां जाताकाङ्क्षजन्मविवरे वयोरेकसेवाधिकारे मायालीडं विभवमखिलं मन्यमानस्तृणाय प्रीत्ये विष्णुस्तव च कृतिनः प्रीतिमन्ते भजन्ते वेलावृन्दं प्रसमनफलं वैदिकधर्मसेतुं सेवी देवी द्विदशमहिलमौलिमालरत्नं ते सिद्धिक्षेत्रं समितपदां सम्पदां पादपद्मं यस्मिन्निषण्णमितशिरसो योपयत्वा शरीरं वत्तिष्यन्ते मितवसुदेवासुदेवस्य धन्याः सिघ्नैरमृतलहरीलब्धब्रह्मचर्यैः गर्मे तापत्रय विरचिते गाढतत्त्वं क्षणं मामा किञ्चिन्यग्लपिति मनोघैराद्रियेधाः कटाक्षैः सम्पद्यन्ते भवभयतो भवान् भवत्प्रसादात् भावा सर्वे भगवति अरो भगवते अरे भुक्ते मुदे लयन्तः या किञ्चित् महामती भयशीतलोधारशीलाम्भयो भूयोदिस्महतं मङ्गलानां प्रबन्धां माता देवी त्वमपि भगवान् वासुदेवः पिता मे जातस्वहं जन्मयोरेकलक्ष्यं दय्याः दत्तो युष्मपरिजनतया देशकैरप्यत्वस्तुं किं ते भूयः प्रेमदि किल स्मेरवक्ते भाषे कल्याणनामकमविकमलनिधिः कापि कारुण्यसीमा नित्यामोदनिगमोत्समौलिमन्दारमाला
सम्बध्येव्यामधुजेन सन्निधत्तां सदा मेतैषा देवी सकलभुवनप्रार्थना कामधेनुः उपचितगुरु भक्तिरुदितं वेङ्कटेशकलिकल्शनिवृत्यै कल्पमानां प्रजानां सञ्चलनलयाः स्तोत्रमे पठन् सकलकुशलसीमा सार्वभौमा भवन्ति श्रीमद्वेङ्कटनाथार्य कवितार्केसरि वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा इति श्रीमद्वेदान्तदेशिकविश्वश्रीस्तुतिः स्वस्ति।